भगिनी, अस्य मासस्य पत्रिका आगता। का पत्रिका? सम्भाषणसन्देशः। अहमपि गतमासस्य पत्रिकां पठितवती। कठिना नासीत्। एषा तस्या पत्रिकायाः विशेषता। यथा वयं सम्भाषामहे तथा एव भवति। सम्भाषणसन्देशः वाक्पुष्पाणां सुगन्धकः सरलभाषया लोकं संस्कृतेन संयोजयति। अस्यां किं किं भवति भगिनी? गीतानि, कथाः भवन्ति, लघु लघु कथाः भवन्ति। इतिहासविषयाः अपि भवन्ति। एतस्यां पत्रिकायां महात्मनां जीवने लघु लघु घटनाः भवन्ति। सम्भाषणसन्देशः पठितुम् अतिसुलभः। तर्हि अस्माकं विद्यालयपाठानि वा न भवति वा? न, संवादरूपेण भवति। आम्, अपरं विशेषं प्रतिमासं चालक्कुटीति नाम्ना नूतन दशशब्दाः इति विभागः अस्ति। दशशब्दाः तत् किम्? एकः शब्दः स्वीक्रियते, तस्य अर्थः प्रयोगः अपि उच्यते। पर्यायशब्दाः अपि भवन्ति। तानि पठित्वा वयं दैनन्दिनभाषायां प्रयोजयितुं शक्नुमः वा? आम्, स एव उद्देशः। पदरञ्जन इति अपि एकः विभागः अस्ति। तत् किम्? शब्दैः सह लघुक्रीडवत्, पठितुं रमणीयम्। तर्हि बालकानां कृते किमपि अस्ति वा? अस्ति, बालमेधिनी इति विभागः। लघु लघु बालकथाः भवन्ति। भगिनी, नवीनपुस्तकानां विषये ग्रन्थपरिचयाः अपि भवन्ति। तत् सुन्दरं। भाषापाकः इति अपि विभागः अस्ति। व्याकरणं वा? आम्, किन्तु सुलभम्। अस्यां वार्ताः अपि भवन्ति। काः वार्ताः? संस्कृतभारती संस्थायाः कार्यक्रमवार्ताः। भारते, अमेरिकायाम्, अन्येषु देशेषु अपि। अस्य जनवरी मासस्य पत्रिकायाम् उज्जयिन्यां सम्पन्नः संस्कृतभारती अन्ताराष्ट्रीयसंस्कृतलघुचलच्चित्रोत्सवस्य विजेतॄणां विवरणमपि अस्ति। गतमासस्य सञ्चिकायाः प्रतिक्रिया अपि दीयते। तर्हि पठितॄणां स्वमतानि वा? आम्, एषां पत्रिकां पृष्ठतः केचन सन्ति वा? सन्ति। सम्पादकः डाक्टर् जनार्दन हेग्डे महोदयः, सह सम्पादकाः डाक्टर् सचिन् कठारे महोदयः, डाक्टर् सूर्या हेब्बार् महोदयः। व्यवस्थापकः कः? सत्यनारायण महोदयः। प्रकाशकः के नारायण महोदयः। तर्हि सर्वैः पठनीया पत्रिका इव। तथैव क्लेशं विना समये प्राप्ते सर्वे सम्भाषणसन्देशः पठन्तु अद्यारभ्य। संस्कृतमार्गे चरन्ति वदतु